वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य नवाह्निक महाभाष्ये तृतीयाह्निके इको गुणवृद्धि इति सूत्रे तच्छेष तदपवाद क्रोष्ट्रीय मत निरासः पदोपस्थिति पक्ष समर्थनम् इति पाठ्यांशस्य पूर्वभागम् अध्यापयामि। अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति। प्रथमः अंशः किं पुनरयम् अलोन्त्यशेषः आहोस्वित् तदपवादः। कश्चन शङ्कां करोति, अयम् इको गुणवृद्धि इति सूत्रं वर्तते किल, इदं सूत्रम् अलोन्त्यस्य शेषो वा अथवा तदपवादः अलोन्त्यस्य अपवादो वा इति। तत्र कुतः पक्षद्वय विचारणा इति केनचित् प्रश्नः कृतः। तस्य समाधानमुक्तं पक्षद्वयस्य उत्थितिः कथमिति। ततः तटस्थः पृच्छति कश्चात्र विशेषः इति। तदानीं प्रष्टा तच्छेषपक्षे एते दोषाः वर्तन्ते, तदपवादपक्षे एते दोषाः वर्तन्ते इति दोषप्रदर्शनं कृतवान्। तयोः प्रथमपक्षः वर्तते तच्छेषपक्षः। तत्र मिदि मृद्यादिषु इग्रहणं कर्तव्यम् इति द्वितीयः अंशः। तच्छेषः तस्य शेषः तच्छेषः इत्यर्थे तस्य अलोन्त्यस्य इत्यस्य अयं योगः इको गुणवृद्धि इति शेषः भवति इति पक्षे मिदि मृज्यादिषु इग्रहणं कर्तव्यम् इति। अन्त्यः इक् न भवति, अतः मिदेर्गुणः इत्यादिषु मिदेः इकः गुणः भवति। एवं रीत्या सर्वत्र इग्रहणं वक्तव्यम् इत्युक्तम्। तृतीयः अंशः सर्वादेशप्रसङ्गश्च अनिगन्तस्य इति। अनिगन्तस्य सर्वादेशप्रसङ्गः इति। तच्छेषपक्षे कथं वर्तते? अङ्गान्त्यस्य एकः गुणः स्यात् अथवा वृद्धिः स्यात् इति। यत्र अङ्गान्त्यः इक् न भवति, नाम अनिगन्तस्थलं, तादृशस्थले अस्याः परिभाषायाः अथवा अलोन्त्यस्य इत्यस्याः वा उपस्थितिः नास्ति। तादृश अनिगन्तस्थले सर्वादेशप्रसङ्गः सार्वधातुक अर्थधातुकयोः प्रतिलक्ष्यं लक्षणं भिद्यते। इगन्तस्थले परिभाषा द्वयस्य उपस्थितिः भवति। अनिगन्तस्थलसम्बन्धि लक्षणं वर्तते। तत्र एकस्य योगस्य अनुपस्थितौ द्वितीयस्यापि अनुपस्थितिः। तदानीं तत्र सर्वादेशप्रसङ्गः कुत्र? याता वाता इति अनिगन्तस्थलं भवति। अयं तृतीयः अंशः। चतुर्थः अंशः अयं दोषः नाम सर्वादेशप्रसङ्गः इति दोषः। प्रथमतः यः अयं तच्छेषः तदपवादः इति विचारम् आरेभे सः समाधानम् एवं वदति। किं कथं वदति इत्युक्तौ सर्वादेशप्रसङ्गः इत्युच्यते, परन्तु अनिगन्तस्थले सार्वधातुकार्धधातुकयोः इत्यस्य प्रवृत्तिः नास्ति। अनिगन्तस्थलसम्बन्धि लक्षणमेव नास्ति, अतः नायं दोषः इति।
तदनन्तरम् उच्यते नायं दोषसमुच्चयः। वस्तुतः तच्छेषपक्षे अयं दोषः नोच्यते। सर्वादेशप्रसङ्गः इति मिदिमृज्यादिषु इग्रहणं वक्तव्यम् इत्यस्य सर्वादेशप्रसङ्गः इत्ययम् उपपादकः भवति, समर्थकयुक्तिः भवति। यतः मिदिमृज्यादिषु तत्र अन्त्यः इक् नास्ति, अतः सर्वादेशः प्रसज्येत, अणिगन्तस्थलं भवति इति। एवं रीत्या तत्र तच्छेषपक्षे दोषाः उक्ताः। अतः तच्छेषपक्षः नैव युक्तः इति पाठ्यांशे विव्रियते। एते अस्य पाठ्यांशस्य मुख्याः अंशाः। उपोद्घातः इको गुणवृद्धि अलोञ्च्यस्य इति सूत्रद्वयं, परिभाषासूत्रद्वयं। तत्र इको गुणवृद्धि इति सूत्रम् अलोञ्च्यशेषो वा अयं योगः अलोञ्च्यस्य इत्यस्य शेषो वा अथवा तस्य अपवादो वा इति। किं पुनरयम् अलोञ्च्यशेषः तदपवादो वा इति कश्चन प्रश्नं करोति। अर्थात् यदि इको गुणवृद्धि अलोञ्च्यस्य अनयोः एकत्र उपस्थितिः, तदानीं यदि विशेष्यविशेषणभावः तदानीं तच्छेषपक्षः, तस्य शेषः तच्छेषः अथवा सः शेषः यस्य सः तच्छेषः। यदि अनयोः योगयोः बाध्यबाधकभावः भवति तदानीं तदपवादपक्षः। एवं पक्षद्वयम् अत्र युज्यते। अनयोः कः पक्षः ग्राह्यः? अर्थात् इको गुणवृद्धि इति तस्य शेषो वा अथवा तस्य अपवादो वा। तटस्थः प्रश्नं करोति, कथं तच्छेषः, कथं तदपवादः? नाम तच्छेषसाधकयुक्तिः का, तदपवादसाधकयुक्तिः का इति। तदानीं प्रष्टा समादधाति। यदि तच्छेष तदपवादयोः प्रष्टा समादधाति इको गुणवृद्धि अलोञ्च्यस्य इत्यनयोः यदि एकवाक्यत्वं तदानीं तच्छेषपक्षः। सार्वधातुकार्धधातुकयोः अङ्गाधिकारे वर्तते। अङ्गस्य इति स्थानषष्ठी, अत एव अलोञ्च्यस्य गुणपदश्रवणं वर्तते। इकः इत्युपतिष्ठते, अङ्गाञ्च्यस्य इकः गुणः भवति इति किल अर्थः। तत्र इको गुणवृद्धि एवमेव अलोञ्च्यस्य अनयोः अत्र उपस्थितिः भवति। तत्र यदि एकवाक्यता अङ्गाञ्च्यस्य इकः गुणः इत्युक्तौ तच्छेषपक्षः। यदि वाक्यभेदः नाम अलोञ्च्यस्य इको गुणवृद्धि, तत्र अङ्गस्य इकः अनयोः सम्बन्धः, तदानीम् अङ्गावयवस्य इकः, अङ्गावयवस्य इकः गुणः भवति इत्युक्तौ अलोञ्च्यस्य इत्यस्य तत्र प्रवृत्तिः न भवति। कुतः न भवति? अङ्गावयवस्य इकः, तत्र संशयः नास्ति। यत्र स्थानषष्ठी तत्रैव प्रवर्तते। एवं स्थिते अङ्गावयवः इक् कदाचित् अन्त्यः भवति, कदाचित् अनन्त्यः भवति। एवं वाक्यभेदः नाम अङ्गस्य इकः गुणः
नाम अंगावयवस्य इकः गुणः इति। तदनन्तरम् अलोञ्चस्य विधयः भवन्ति इति विषयभेदः वर्तते। तदा तदपवादपक्षः। यदि तच्छेषपक्षः स्वीक्रियेत तदानीं कथम् अर्थः वर्तते? अंगांच्यस्य इकः गुणः भवति अथवा अंगस्य अंच्यस्य अलः इकः गुणः भवति। अंगस्य इकः अंच्यस्य अलः, अंगांच्यस्य इकः अयमेकः, अंगस्य इकः अलः अंच्यस्य भवति। तत्र फले वैलक्षण्यं नास्ति, अर्थेपि वैलक्षण्यं नास्ति, केवलम् इकः इत्यस्य विशेष्यत्वं वा अलोञ्च्यस्य इत्यस्य विशेष्यत्वं वा इत्यत्र। यदि तच्छेषपक्षः स्वीक्रियेत तदानीं मिदि मृजि पुगन्तलघूपध रुचि दृशि क्षिप्र क्षुद्रेषु इग्रहणं कर्तव्यं। मिदेर्गुणः मृजेर्वृद्धिः पुगन्तलघूपधस्य च एतादृशेषु स्थलेषु इग्रहणं कर्तव्यं मिदेः गुणः इति। मिदेः कस्य भवति इति न ज्ञायते। यदि एका परिभाषा नोपतिष्ठेत तर्हि द्वितीयस्याः अपि उपस्थितिः न भवति। अतः मिदेः इकः गुणः भवति, मृजेः इकः गुणः भवति इति अयमेकः दोषः। अन्यः दोषः सर्वादेशप्रसङ्गश्च अनिगन्तस्य इति। अनिगन्तस्थले सर्वादेशप्रसङ्गः याता वाता सार्वधातुकस्थलं वर्तते अथवा सार्वधातुकार्थधातुकयोः इति सूत्रम्। तत्र इगन्तस्थलं वर्तते, अनिगन्तस्थलमपि वर्तते। प्रतिलक्ष्यं लक्षणभेदात् इगन्तलक्ष्यसम्बन्धि लक्षणमन्यत्, अनिगन्तलक्ष्यसम्बन्धि लक्षणम् अन्यत्। यत् अनिगन्तसम्बन्धि लक्षणं वर्तते तत्र एकस्याः परिभाषायाः अनुपस्थित्या द्वितीयस्याः परिभाषायाः अनुपस्थितिः इति तत्र सर्वादेशप्रसङ्गः पाठ्यांशे विव्रियते। याता वाता अयं दोषः परिहृतः। तदनन्तरमुक्तं नायं दोषसमुच्चयः, नाम पूर्वं यः दोषः उक्तः तस्य दोषस्य उपपादकवचनमेव एतत्, न एदं दोषान्तरम् इति। एवं रीत्या तच्छेषपक्षे दोषाः उक्ताः ते च परिहृताः, पुनः अनेनिजुः इत्यादौ दोषाः उक्ताः। अतः तच्छेषपक्षः दोषग्रस्तः इति तत्र उक्तं वर्तते। तदनन्तरं पाठ्यांशस्य उत्तरभागः यदि तदपवादपक्षः स्वीक्रियेत, अर्थात् अलोञ्च्यस्य इत्यस्य इको गुणवृद्धि इति अपवादः। यदि अपवादः तर्हि अंच्यस्य अनंच्यस्य इंगमात्रस्य सः इक् अंच्ये भवतु अथवा अनंच्ये भवतु। यदि तदपवादपक्षः तस्य अपवादः तदपवादः तदानीं जुसि जुसि च सार्वधातुकार्धधातुकयोः ह्रस्वादि ओर्गुणेषु एतेषु अनन्त्यप्रतिषेधः वक्तव्यः। अनन्त्यस्य तत्र गुणः वृद्धिर्वा प्राप्नोति तस्य प्रतिषेधः वक्तव्यः। जुसि च इति गुणः यथा अंच्यस्य प्राप्नोति तथा अनन्त्यस्यापि प्राप्नोति, तस्य प्रतिषेधः वक्तव्यः इति। तत्रापि बहवः
एवं रीत्या दोषाः उक्ताः। अतः तदपवादपक्षोऽपि दोषग्रस्तः। पूर्वोक्तरीत्या तच्छेषपक्षः दोषग्रस्तः, एवं तदपवादपक्षोऽपि दोषग्रस्तः। ततः क्रोष्ट्रीयैः किमुक्तम्? एतत् परिभाषान्तरं, स्वतन्त्रपरिभाषा इको गुणवृत्ति। अलोन्च्यस्य इत्यनेन अस्याः सम्बन्धः नास्ति इति क्रोष्ट्रीयमतं किञ्चित् वर्तते, तदपि निरस्तम्। अन्ते पदोपस्थितिपक्षः सिद्धान्तितः। इको गुणवृद्धि इति पदोपस्थापकपरिभाषा। अनया परिभाषया इकस् इकः इति पदम् उपतिष्ठते इति पदोपस्थितिपक्षः सिद्धान्तीकृतः। अन्ते स्थानिनिर्देशपक्षः कश्चन विचारितः। मिदेर्गुणः, मिदेः मिदः इहि, तत्र स्थानी अपि निर्दिष्टः। पुगन्तलघुपदस्य च तत्रापि निर्दिष्टः, रुच्छत्र्यूतां तत्रापि निर्दिष्टः इति कश्चन स्थानिनिर्देशपक्षः उपस्थापितः, परन्तु पदोपस्थितिपक्षः सिद्धान्तितः। प्रथमतः प्रश्नः जायते, किं पुनरयम् अलोन्च्यशेषः आहोस्विद् अलोन्च्यापवादः इति। भाष्यपङ्क्तिः एवं वर्तते। किं पुनरयम् अलोन्च्यशेषः, कश्चन प्रष्टा एवम् आक्षिपति। किं पुनरयम् अलोन्च्यशेषः आहोस्विद् अलोन्च्यापवादः। कोऽयम् अलोन्च्यशेषः, कः अलोन्च्यापवादः, कः तच्छेषः? अलोन्च्यशेषः नाम तच्छेषः, अलोन्च्यापवादः तदपवादः। कुतः पक्षद्वयस्य उत्थितिः इति प्रथमतः विचारणीयम्। तत्र अलोन्च्यस्य इति वर्तते, युको गुणवृद्धि इति सूत्रमपि वर्तते। सार्वधातुकार्धातुकयोः इत्यत्र स्तोपस्थापकलिङ्गं वर्तते, अङ्गस्य इति स्थानषष्ठी वर्तते, अतः अलोन्च्यस्य प्रवर्तते। गुणपदश्रवणं वर्तते, अत एव युको गुणवृद्धि प्रवर्तते। तयोः यदि विशेष्यविशेषणभावः तदानीं तच्छेषपक्षः, यदि बाध्यबाधकभावः तदानीं तदपवादपक्षः। इदानीं तटस्थः पृच्छति, कथं वा तच्छेषः, कथं वा तदपवादः, कथं तच्छेषः, कथं तदपवादः, उभयोः पक्षयोः सम्भवः कथं? कुतः? गुणानां च परार्थत्वात् असम्बन्धः समत्वात् स्यात् इति किल न्यायः। गुणानां च परार्थत्वं, राज्ञः समीपे द्वौ सेवकौ वर्तेते इति चिन्तयामः। द्वयोः तयोः मध्ये परस्परम् उपकार्योपकारकभावः न वर्तते। राजानम् उपकुरुतः एतौ द्वौ। एवं प्रकृते अलोन्च्यस्य गुणसूत्रं नाम अप्रधान परिभाषा सूत्रम्। एवं युको गुणवृद्धि, अनयोः उपकार्योपकारकभावः न वर्तते किल, कथं तच्छेषः? यत्र सम्बन्धः वर्तते द्वयोः, तत्रैव द्वयोः विरोधः अथवा स्नेहो वा दृश्यते। इदानीं प्रकृते अलोन्च्यस्य युको गुणवृद्धि अनयोः सम्बन्धः एव नास्ति। यदि सम्बन्धः नास्ति तर्हि कथं तदपवादः? अतः तटस्थः एतन् मनसि निधाय पृच्छति, कथं वा तच्छेषः, कथं वा तदपवादः इति। इदानीं प्रष्टा समादधाति। प्रष्टा नाम आदौ पृष्टवान्, कथं
किं पुनरयं तच्छेषः अलोञ्चशेषः आहोस्वित् अलोञ्च्यापवादः इति। प्रष्टा तटस्थस्य यः संशयः वर्तते तस्य संशयस्य निवृत्तिं करोति। एकं वाक्यं तर्हि तच्छेषः, अर्थात् इको गुणवृद्धि अलोञ्च्यस्य अनयोः उपस्थितिः कुत्र सार्वधातुक अर्धधातुकयोः। यदि अनयोः विशेष्य विशेषण भावः अर्थात विशेष्य विशेषण भावे स्वेच्छा वर्तते, एवंच इको गुणवृद्धि इत्यस्य विशेष्यत्वं वा अथवा अलोञ्च्यस्य अस्य विशेष्यत्वं वा, इदानीं तयोः विशेष्य विशेषण भावे कामचारात् इकः विशेष्यत्वम् इति चिन्तयामः। तदानीम् अंगस्य अलोञ्च्यस्य अनयोः परस्परम् अन्वयः। इकः विशेष्यत्वं, तदानीम् अंगाञ्च्यस्य अलः इकः गुणः भवति। यदि अंगस्य इकः अनयोः परस्परं सम्बन्धः वर्तते तर्हि अलोञ्च्यस्य इत्यस्य विशेष्यत्वं। तदानीं वाक्यार्थः कथं वर्तते? अंगस्य इकः अंच्यस्य अलः गुणः भवति। अंगस्य इकः अंच्यस्य अलः गुणः भवति। अंगाञ्च्यः इक् सः अंच्य अलेव भवति, अर्थात् तत्र अर्धे भेदः नास्ति, परन्तु कुत्र भेदः वर्तते? इकः विशेष्यत्वं वा अलोञ्च्यस्य इत्यस्य विशेष्यत्वं वा इति। तस्य शेषः तच्छेषः, तस्य अलोञ्च्यस्य इत्यस्य शेषः। तदानीं तस्य शेषः तस्य अलोञ्च्यस्य इत्यस्य कः शेषः? इको गुणवृद्धि। तदानीम् इकः इत्यस्य विशेष्यत्वं। तच्छेष इत्यस्य सः शेषः यस्य सः तच्छेषः, सः अलोञ्च्यस्येति यस्य शेषः इको गुणवृद्धि इत्यस्य शेषः। तदानीं सः शेषः सः अलोञ्च्यस्य तस्य विशेष्यत्वम्। अस्मिन् पक्षे अलोञ्च्यस्य इत्यस्य विशेष्यत्वं। तदानीम् अंगाञ्च्यस्य इकः इति नास्ति, अंगस्य अलः अलोञ्च्यस्य इत्यस्य विशेष्यत्वं किल। तदानीम् अर्थः कथं वर्तते? अंगस्य इकः अंगस्य इकः अंच्यस्य अलः गुणः भवति इति। एवं रीत्या तच्छेषः इत्युक्तौ तस्य शेषः तच्छेषः अथवा सः शेषः यस्य सः तच्छेषः। नाम वाक्यार्धे वैलक्षण्यं वर्तते, अर्धे वैलक्षण्यं तावत् नास्ति। एवं रीत्या तच्छेषपक्षे द्विधा वाक्यार्थः वक्तुं शक्यते। अंगाञ्च्यस्य अलः इकः गुणः भवति, इकः विशेष्यत्वम्, अथवा अंगस्य इकः अंच्यस्य अलः गुणः भवति। कस्य विशेष्यत्वम्? अलोञ्च्यस्य, तस्य विशेष्यत्वम्। अयं तच्छेषपक्षः। तदपवादः तस्य अपवादः तदपवादः, तस्य अलोञ्च्यस्य इत्यस्य अपवादः। सार्वधातुकार्थधातुकयोः अंगाधिकारे वर्तते इदं सूत्रम्। अंगस्य इति अधिक्रियते। स्थानषष्ठी इकः इको गुणवृद्धि गुणपदश्रवणेन इको गुणवृद्धि उपतिष्ठते, नाम इकः इत्युपतिष्ठते। अंगस्य अत्र इकः इत्युपतिष्ठते इत्युक्तं किल, अलोञ्च्यस्य इत्यस्य उपस्थितिः अस्ति वा न वा इति विचारणीयम्। कथं वर्तते? अंगस्य इकः तयोः परस्परं सम्बन्धः। अंगस्य इकः तत्र समानाधिकरण्यं
नैव संगच्छते। ततः अंगावयवस्य इकः इति वक्तव्यम्। अंगस्येति अवयवषष्ठी। यदा अंगावयवस्य इकः इत्युक्तं तदानीं स्थानषष्ठ्याः अभावेन अलोञ्चस्य इत्यस्य प्रवृत्तिः न भवति। एवञ्च अंगावयवस्य इकः गुणः भवति। तदानीम् अंगावयवस्य इकः, अंगावयवः इक् कदाचित् अन्त्यः भवति, कदाचित् अनन्त्योऽपि भवति। अंगावयवस्य इकः इत्युक्तौ तत्र अलोञ्चस्य इत्यस्य उपस्थितिः नास्ति। ततः अंगावयवस्य इकः गुणः अन्त्यः अनन्त्यो वा इति। यदि अन्त्यः तर्हि अलोञ्चस्य इति, यदि अन्त्यः तर्हि अलोञ्चस्य इति। वस्तुतः तस्यापि प्रयोजनं नास्ति। अलोञ्चस्य इति कुत्र प्रवर्तते? अलोञ्चस्य इति अन्त्यविधिविषये। यत्र स्थानषष्ठी निर्दिश्यते तत्र तत्कार्यम् अन्त्यस्य अरः प्रवर्तते। एवञ्च अलोञ्चस्य इत्यस्य विषयः अन्यः। इको गुणवृद्धि तत्र अन्त्यः इगपि गृह्यते, अनन्त्यः इगपि गृह्यते। एवं रीत्या अनयोः भिन्नविषयत्वं वर्तते। कयोः? इको गुणवृद्धि एवं अलोञ्चस्य। एवं इको गुणवृद्धि अन्त्यस्य अनन्त्यस्य एवं अलोञ्चस्य केवलम् अन्त्यस्यैव इति भिन्नविषयत्वेन नानावाक्यत्वं। यत्र नानावाक्यत्वं तदानीं तदपवादपक्षः, तस्य अपवादः तदपवादः। अलोञ्चस्य इत्यस्य इको गुणवृद्धि इति अपवादः भवति। एवं पक्षद्वयलाभे तटस्थः पुनः पृच्छते कश्चात्र विशेषः इति। कश्चात्र विशेषः? तच्छेषपक्षे कः विशेषः, तदपवादपक्षे कः विशेषः इत्युक्तौ प्रश्न वर्तते किल। आदौ किं पुनरयम् अलोञ्चशेषः आहोस्वित् अलोञ्च्यापवादः सः। इदानीं कश्चात्र विशेषः इति तटस्थस्य यः प्रश्नः वर्तते तस्य समाधानं वदति। तच्छेषपक्षः एवं वर्तते, तदपवादपक्षः एवं वर्तते। अत्र एते विशेषाः, अत्र एते विशेषाः, अनयोः कः ग्राह्यः इति। आदौ तच्छेषः, तस्य शेषः तच्छेषः। पूर्वमेव उक्तं तच्छेषः इत्युक्तौ षष्ठी तत्पुरुषः भवितुमर्हति। एवमेव बहुव्रीहिसमासोऽपि भवितुमर्हति। अंगान्त्यस्य इकः इति इकः विशेष्यत्वम् अथवा अंगस्य इकः अन्त्यस्य अलः इत्युक्तौ अलोञ्चस्य इत्यस्य विशेष्यत्वम्। तत्र तच्छेषपक्षे दोषाः वर्तन्ते। यदि वृद्धिः गुणः अलोञ्चस्य इत्युच्यते, नाम अंगान्त्यस्य इकः गुणः अन्त्यस्य इत्युच्यते, तर्हि मिदि मृज्यादिषु इकः अन्त्यत्वं नास्ति, तर्हि तत्र गुणस्य वृद्धेः वा प्रवृत्तिः न भवेत्। तदर्थं इग्रहणं कर्तव्यम्। पश्यामः मिदेर्गुणः, मिदेर्गुणः अंगस्य इत्यधिक्रियते। तत्र अंगान्त्यस्य इकः गुणः इति वक्तव्यम्। परन्तु अलोञ्चस्य अन्त्यः इक् नास्ति, मिद् दकारः वर्तते। यदि अन्त्यः इक् नास्ति तदानीम् अलोञ्चस्य इत्यस्याः परिभाषायाः प्रवृत्तिः नास्ति।
एकस्याः परिभाषायाः अप्रवृत्तौ द्वितीयस्याः अपि अप्रवृत्तिः अर्थात् इको गुणवृद्धि इत्यपि न प्रवर्तेत। तदानीं मिदेर्गुणः इत्यत्र कस्य गुणः भवति इति संशयः भवति। अतः तत्र इग्रहणं कर्तव्यं। मिदेः इकः गुणः भवति। मेध्यति मिद् धातोः लटि प्रथमपुरुषैकवचने मिदेर्गुणः। मिद् इत्यत्र तदवयवस्य नाम इग्रहणे कृते इकः गुणे मेध्यति इति रूपं सिद्ध्यति। एवं मृजेर्वृद्धिः मृजूष शुद्धौ मार्ष्टि मृज अत्र मृजति मृजेर्वृद्धिः वृद्धौ मार्ज जकारस्य षत्वं प्रश्च ष्टुत्वं मार्ष्टि एवं रूपं भवति। अत्र अङ्गाञ्च्यस्य इकः इत्युक्तौ अलोञ्च्यस्य इत्यस्याः प्रवृत्तिः नास्ति। एकस्याः अप्रवृत्तौ द्वितीयस्याः अपि प्रवृत्तिः न भवति। तदानीं तत्र कस्य प्रवर्तेत इति संशयः। तदर्थम् इग्रहणं कर्तव्यं। मृजेः इकः वृद्धिः भवति। एवं पुगन्तलघूपधस्य च भेत्ता इति। भेत्ता भिदिर्धातोः लुट् अथवा तृच् प्रत्ययान्तं रूपं लुट् भेत्ता। अत्र अंच्यः इक्ना भिद् इत्यत्र अतः अत्रापि संशयः भवति। लघूपधस्य अङ्गस्य इक् अङ्गान्त्यः इक् न भवति। तदानीम् इकः गुणः भवति इति वक्तव्यम्। एवमेव रुच्यत्रियुतां गुणः रुच्यधातोः गुणः विधीयते आनर्च्य इति। तत्र रुच् गुणे अर्च् इति भवितव्यम्। अर्च् तदनन्तरम् अतादेः आनर्च्य रूपं सिद्ध्यति। तत्र न विचारः। अत्र कुत्र विचारः? गुणः रुच्यधातोः रुच्यत्रियुताम् इति सूत्रेण गुणः कर्तव्यः। लिट् रूपं तत्र अंशः इक् न भवति। अतः इकः गुणसम्पादनाय इग्रहणं कर्तव्यम्। एवमेव रुदृशोऽङ्गि गुणः अदर्शत् दृशिर्धातोः लुङ् इरितो वा चिलिप्रत्ययः चिलेः अङादेशः इरितो वा अङादेशपक्षे अदर्शत् नो चेत् अद्राक्षेत्। अदर्शत् अत्र दृश् रुदृशोऽङ्गि गुणः अङिपरे दृश् इत्यस्य गुणः कर्तव्यः। अंशः इक् नास्ति। अतः इकः गुणः भवति इति विशेषरूपेण वक्तव्यम्। एवं क्षेपिष्ठं क्षोदिष्ठं स्थूलदूर पूर्वस्य च गुणः तत्र क्षिप्र क्षुद्र अतिशायने तमभिष्ठनौ इष्ठन् प्रत्यये किं विधीयते स्थूलदूर इत्यादिना? रेफस्य लोपः पूर्वस्य गुणः क्षिप् रेफस्य लोपे रेफ समुदायस्य लोपे क्षिप् क्षिप क्षिप् तत्र पूर्वस्य गुणः कर्तव्यः। इदानीम् अंशः इक् न भवति। अतः क्षिप्र क्षुद्र विषये इकः गुणः भवति इति विशेषरूपेण वक्तव्यम्। एवं रीत्या तच्छेषपक्षे एते दोषाः वर्तन्ते। तच्छेषपक्षे द्वितीयः दोषः उच्यते सर्वादेशप्रसङ्गश्च अनिगन्तस्य इति। अनिगन्तस्थले सर्वादेशप्रसङ्गः इति कथम् उपपादनीयं? सार्वधातुकार्धधातुकयोः इति। तत्र याता
వాత वस्तुतः अनयोः सम्बन्धः नास्ति कथं सर्वादेश प्रसङ्गः इति अनन्तरम् उपपादयामि। अत्र एतत् इगन्तस्थलं न भवति, अतः अनिगन्तस्थलं भवति। अनिगन्तस्थले तत्र गुणः इत्युक्तौ कस्य गुणः अंत्यस्य अथवा इकः इति कोऽपि नास्ति। तदानीं समुदायस्य गुणः प्राप्नुयात्। अत्र अयं विशेषः लक्ष्यभेदेन लक्षणं भिद्यते। पूर्वमुक्तं किल, याता इत्यत्र सार्वधातुकार्धातुकयोः इति कथम् इति लक्ष्यभेदेन लक्षणं भिद्यते। एकैकस्य लक्ष्यस्य एकैकं लक्षणम् इति। इगन्तलक्ष्यानि भिन्नानि, अनिगन्तलक्ष्यानि अन्यानि वर्तन्ते। उभयत्रापि परिभाषयोः प्रवृत्तिः वक्तव्या। इदानीम् इगन्त यदि भूधातुं स्वीकुर्मः इगन्तः भवति। इगन्तलक्ष्यविषयकलक्षणं तत् सार्वधातुकार्धातुकयोः इति अन्यत् भवति। एवम् अनिगन्तलक्ष्यविषयकलक्षणम् अन्यत्। इदानीम् अनिगन्तलक्ष्यविषयकलक्षणं स्वीकुर्मः, तत्र अन्त्यः इक् न भवति, तर्हि अलोन्त्यस्य इति न प्रवर्तते। कुतः? अलोन्त्यस्य इति अन्त्ये अलि उपसंहृता न भवति। अतः अलोन्त्यस्य इत्यस्याः एकस्याः अभावे द्वितीया इको गुणवृद्धि इत्यपि न प्रवर्तते। तदानीम् अङ्गस्य गुणः। यदि अङ्गस्य गुणः तर्हि सर्वादेशः। या इति अङ्गस्य आर्धधातुकपरत्वं वर्तते सार्वधातुकार्धधातुकयोः। सार्वधातुकार्धधातुकयोः अनेन सूत्रेण सम्पूर्णस्य अङ्गस्य गुणः प्रसज्येत इति। सर्वस्य प्रसज्येत नाम या इति अङ्गं भवति, यस्मात् प्रत्ययविधिस्तदादि प्रत्यये अङ्गम् इति। तत्र तृच् प्रत्ययनिरूपितम् अङ्गम् अथवा लुट् तन्निरूपितम् अङ्गं या इति भवति। अङ्गस्य गुणः इति अङ्गस्य गुणः तर्हि सर्वस्यापि गुणः प्रसज्येत इति तच्छेषपक्षे दोषः। एतावत्पर्यन्तम् एकदेशिना किमुक्तम्? अलोन्त्यस्य इति परिभाषासूत्रम्, इको गुणवृद्धि इति परिभाषासूत्रं वर्तते। अलोन्त्यस्य इति षष्ठी वर्तते, अङ्गस्य इत्यपि षष्ठी वर्तते। अलोन्त्यस्य इति षष्ठी कुत्र उपसंहृता भवति? अङ्गस्यान्त्ये अलि इकि उपसंहृता भवति। अङ्गस्य अन्त्ये अलि इकि अलोन्त्यस्य इति षष्ठी उपसंहृता भवति। अङ्गस्य इति स्थानषष्ठी वर्तते किल, इगन्ते अन्त्ये अलि उपसंहृता भवति। एवञ्च इगन्तस्थले द्वयोः उपस्थितिः भवति। कयोः द्वयोः? इको गुणवृद्धि एवं अलोन्त्यस्य। अनिगन्तस्थले एकस्याः असम्भवे द्वितीयस्याः अपि असम्भव एव इति एकदेशिनः प्रश्नः। सिद्धान्त्येकदेशी इदानीं समादधाति गुणाः कृतात्मसंस्कारं प्रधानं प्रतिपद्यन्ते। पूर्वं किमुक्तं? गुणाः परस्परं नोपकुर्वन्ति इति किल। गुणाः परार्धत्वात् असम्बन्धः, गुणानाञ्च परार्धत्वात् असम्बन्धः इति। इदानीम् उच्यते गुणाः कृतात्मसंस्कारम् आत्मसंस्कारानन्तरं प्रधानं प्रतिपद्यन्ते। तेषामपि परस्परम् उपकार्योपकारकभावः वर्तते। एवञ्च
सार्वधातुकार्धधातुकयोः इत्यत्र स्वोपस्थापकलिङ्गमस्ति। गुणपदश्रवणं वर्तते, इको गुणवृद्धि। अङ्गस्य तत्र षष्ठी वर्तते, अतः अलोन्त्यस्य उभयोरपि उपस्थितिः। एवञ्च अङ्गान्त्यस्य अलः इकः गुणः भवति इति इगन्तमात्रविषयकत्वं। नाम सार्वधातुकार्धातुकयोः इति इगन्तमात्रविषयकं भवति। भवदुक्तरीत्या अनिगन्तस्थले सार्वधातुकार्धातुकयोः कथं प्रवर्तते? याता इत्यत्र अस्य प्रसक्तिः कथम्? अतः अनिगन्तस्थले प्रसक्तेरेव अभावेन तत्र सर्वादेशप्रसङ्गश्च इति दोषस्य अवकाशः नास्ति इति एवं रीत्या सिद्धान्त्येकदेशी दोषं परिहृतवान्। इदानीं कश्चात्र विशेषः इति किल कश्चन पृष्टवान्, सः कथयति सर्वादेशप्रसङ्गश्च अनिगन्तस्य इति किल पूर्वं दोषः उक्तः। अयं दोषः वारितः पूर्वम्। इदानीम् अयं पृष्ट नाम आहोस्वित् अलोन्त्यापवादः किं पुनरयम् अलोन्त्यशेषः इति यः पृष्टा वर्तते सः कथयति नेदं दोषान्तरं नाम सर्वादेशप्रसङ्गश्च अनिगन्तस्य अनेन पार्थक्येन दोषः नोच्यते, किन्तु पूर्वं यः दोषः उक्तः तस्य दोषस्य उपपादकम् एतद्वचनं। पूर्वतनदोषः कः? मिति मृज्यादिषु इग्रहणं कर्तव्यं। यदि इग्रहणं न क्रियेत तर्हि सर्वस्य आदेशः स्यात्। मिदेः गुणः इकः इति। यदि इग्रहणं न स्यात् तर्हि तदानीं मिदेः गुणः अङ्गस्य गुणः, तर्हि अलोन्त्यस्य इत्यस्य प्रवृत्तिः नास्ति, इको गुणवृद्धि तस्यापि प्रवृत्तिः नास्ति, तर्हि सर्वस्य गुणः प्रसज्येत। सर्वस्य यातावाता इत्यत्र न, किन्तु मिदेः गुणः मृजेर्वृद्धिः सर्वस्यापि अङ्गस्य आदेशः प्रसज्येत। एवं रीत्या तच्छेषपक्षः दोषग्रस्तः। तच्छेषपक्षे मिदि मृज्यादिषु दोषाः वर्तन्ते, अतः अयं पक्षः दोषग्रस्तः।